नमो भगवते वासुदेवाय। श्रीकृष्णाय गोविन्दाय नमो नमः। ॐ आइ हम वाल्मीकि रामायणसँ एकटा प्रसङ्ग लै छी जे आदित्य हृदय नामक स्तोत्रसँ प्रसिद्ध अछि। आदित्य माने सूर्य होइ छै, तऽ ओ आदित्य हृदय स्तोत्रके पाठ कयलासँ से महापुण्य लोक सञ्चित कऽ लैए। आदित्य हृदयके पाठ जखन भगवान रामके रावणके मारैमे बारम्बार एकटा मस्तक काटै छथिन तऽ दोसर भऽ जाइ छै, दोसर कटै छै तऽ तेसरो कटै छै, एवं कटिते रहि गेलै। तऽ ई एकटा अद्भुत लीला भेलै जे किया ने मरै छै। तऽ रावणके तऽ से नाभिमे से छलैए अमृत। ई बात जखन विभीषण भगवान रामके कहलकनि तऽ तखन ओ रास्ता पर भगवान अयलाह। आब तखन ओ थाकि गेल छलाह। ताहिसँ पूर्वे से भगवान से हुनका राम के कहल गेलनि, अगस्त जी कहलखिन। अगस्त जी द्वारा से आदित्य हृदय स्तोत्रके पाठ कयलासँ रावणके मरैमे देरी नहि लागतै। ई सएह स्तोत्र छियै। ओना ई श्राद्धक क्रियामे सेहो ओतबे सार्थक होइ छै। तऽ आइ हम वएह अहुना पाठ कयलासँ वा सुनलासँ से अपूर्व लाभ छै। लोकके अनेक सङ्कट विघ्न दूर भऽ जाइ छै। तैँ लऽ कऽ ई आदित्य हृदय स्तोत्र पाठ हम आइ समस्त जन समुदायके श्रोता बन्धुवर्ग जे छथि, जिज्ञासु लोकनि, हुनको जिज्ञासाके शान्ति हेतनि। तऽ हम आइ आदित्य हृदयके पाठ कऽ रहल छी। ई एहिमे छै विनियोग आर ऋष्यादिन्यास, करन्यास, हृदयादि अङ्गन्यास इत्यादि न्यासपूर्वक से एकर पाठ होइत अछि। आब हम सएह पहिने विनियोग करी। आदित्य हृदय नामक जे स्तोत्र छै तकर प्रथम विनियोग पहिने शुरू करी। ओम अस्य आदित्य हृदय स्तोत्र मंत्रस्यागस्त्यैखिलस्तु छन्दः आदित्य हृदय भूतो भगवान ब्रह्मा देवता निरस्ता शेख विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। जय प्राप्त सेहो एहिसँ होइ छै आर ब्रह्म विद्याके सिद्धि सेहो होइ छै। आब अगस्त हृदय नमः, एहिसँ से मस्तकके छूबी। अनुष्टुप छंद से नमः, एहिसँ मुँहके छूबी। आदित्य हृदय भूत ब्रह्म देवता ये नमः, हृदयके छूबी। ओम बीजाय नमः, गुह्यस्थान एहिठाम नदी मार्गके जगहमे जे स्पर्श कऽ ली। रश्मिमन्ते शक्तये नमः, एहिसँ दुनू पैरके छुबि ली। ओम तत्सवितुर इत्यादि गायत्री कीलकाय नमः, एहिसँ नाभि ढोरहीके छुबि ली। आर करन्यास ओम रश्मिमते अंगुष्ठाभ्याम नमः, दुनू औँठाके छुबी। ओम समुद्रते तर्जनीभ्याम नमः, दुनू आङ्गुरके छुबी। ओम देवासुर नमस्कृताय नमः, ई मध्यमा आङ्गुरके छुबी। ओम विभत्सते अनामिकाभ्याम नमः, अनामिका आङ्गुरके छुबी। ओम भास्कराय कनिष्ठिकाभ्याम नमः, छोटका आङ्गुर जे छै तकरा छुबी। ओम भुवनेश्वराय कर्णपृष्ठाभ्याम नमः आबि कऽ एना कऽ चुटकी बजाबी। आब हृदयादि अङ्गन्यास। ओम रश्मिमते हृदयाय नमः, हृदयके छूबी। ओम समुद्यते शिरसे स्वाहा, मस्तकके छूबी। ओम देवासुर नमस्कृताय सिखाइए बखत मस्तिष्कके छूबी। ओम विवस्वते कवचाय हुम, बामा हाथके पहिने तकर बाद दहिना हाथके ओहिसँ ऊपरमे कऽ राखी, जेना हम एखन कयलहुँ हँ। ओम भास्कराय नेत्रत्रयाय बौखत, दुनू आँखिके छूबी। आ ओम भुवनेश्वराय अस्त्राय फट कहि कऽ चुटकी बजाबी। इएह ई भेलै न्यास। तकर बाद गायत्री मन्त्रके पाठ करी। ओम भूर्भुवः ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। एतेक कयलाके बाद तकर बाद पाठ शुरू करी, तखन ओ सार्थक होइ छै। तेँ हम ई काज कयलहुँ। आब हम से आब पाठ करै छी। श्री आदित्य हृदय स्तोत्रम, ई अगस्त जी द्वारा से भगवान रामके से सुनौने रहथिन आ भगवान राम ई पाठ कऽ के तखन रावणके वध कऽ सकल, अन्यथा बड़ा कठिन छलै रावणक वध। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चागतो दृष्ट्वा युद्धाय समुपस्थितं देवतैः स महा समागम्य दक्षिणोऽध्यागतो स्वयम् उपगम्य ब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वादरिं वत्स समरे विलिख्यसे। आदित्ये हृदयं पूर्णं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको जेख तेजस्वी रश्मिभावनः एक देवासुरगणान् लोकान् पातिकभस्तिभिः एक ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनन्द्रः कालो जमः सोमो हिमापतिः पितरो बसवः साध्या अश्विनोप मरुतौ मनुः वायुर्वह्निः प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यनेत्रा दिवाकरः हरिदस्वः सहस्रार्थे सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भो त्वष्टानात्तण्डुकोंशुमान् हिरण्यगर्भः तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खस्य शिरवाहनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घरवृष्टिरिवां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिलविश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेषामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते। नमः पूर्वाय गिरे पश्चिमायाद्रे नमः ज्योतिर्गणानां पते दिनाधिपतये नमः। जयाय जय भद्राय हर्षस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्म प्रबोधाय प्रचंडाय नमोस्तु ते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय मुखे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पदे नमः। तप्तचानिकराभाय हरे विश्वकर्मणे नमस्तवोऽभिविघ्नाय रुचये शोकसाक्षिणे नाशयत्येकवैभूतं तदेव सुरति प्रभो। पायत्येव तपत्येख बर्खत्येख भस्तिभिः एक भू सुप्तेखु जागर्ति भूतेखु परिनिष्ठितः। एक सेवाग्निहोत्रं च फलं चैवाग्निहोतॄणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च दानि कृत्यानि लोकेषु सर्वेषु परमप्रभो एनमापत्कृच्छ्रे खु कान्तारे खुभये खु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूज्य स्वयमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणं दत्त्वा युद्धे विजयिष्यसि। अस्मिन् क्षणे महाबाहो लाभं त्वं जहिष्यसि। एवमुक्त्वा गोगत्यो जगाम स तथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत् तदा धारयामास सुप्रीतो राघवप्रयतात्मवान्। आदित्यं प्रेक्षितत्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। न रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत्। सर्वयत्नेन माता व्रतस्तस्य वधे भवत्। अथ रविर वदन्निवीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरप्रतिसंशयं विजित्वा सुरतरमध्यगतो वचस्त्वरेत्। श्री वाल्मीकि रामायणे युद्धकांडक ई रामायण के ई वृत्तांत सब एखन पढ़लहुँ हेँ। अगस्त ऋषि के द्वारा ई स्तुति से रामके बताओल गेल छलनि। एहिसँ अनेक ग्रह दोषोके शान्ति करऽके लेल ई पाठ सेहो आवश्यक छै। सूर्यके से एहिमे वर्णन छै अधिक, तैँ अगस्त आदित्य माने भेलै सूर्य। तऽ सूर्यक यदि दोष ककरो छै तऽ ओहि दोषके सेहो शान्त करऽमे ई पाठ सहायक होइ छै। तैँ हम आइ सर्वजन हिताय, सर्वजन कल्याणाय, सर्वजन निरोगाय से ई पाठ हम से सुनेलहुँ। ई समय अनुकूल हुए तऽ एकर से लगा दिए अपना मोबाइलमे, तऽ ई पाठ सुनि ली आ सब दिनके सुनी तऽ आर बढ़िआँ। सभक कल्याण एहिमे निहित छै। ई बात कहिकऽ हम एकर अन्त तक आबि रहल छी। आब हम श्री रामाय नमः, रामचन्द्राय नमः, रामभद्राय नमः ई कहि ओम श्री सीतारामाभ्यां नमः ई कहैत हम आब एकर इतिश्री कऽ रहल छी एहि स्तोत्र पाठक।